अस्माकमत्र आसीत् अर्थान्तरसंक्रमितवाच्यध्वनिः। काव्ये प्रधानौ द्वौ प्रकारौ अभिधामूल ध्वनिकाव्यं गुणीभूतव्यङ्ग्यकाव्यम् इति। गुणीभूतव्यङ्ग्यकाव्यं परं वर्ण्यते। इदानीं प्रतिपादनार्थं स्वीकृतवान् ध्वनिकाव्यं। ध्वनिकाव्यस्य प्रधानतया द्वौ प्रकारौ अभिधामूलध्वनिः, लक्षणामूलध्वनिः। इदानीं लक्षणामूलध्वनिं प्रदर्शयन्। लक्षणामूलध्वनौ द्वौ प्रकार, अर्थान्तरसंक्रमितवाच्यध्वनिः, अत्यन्ततिरस्कृतवाच्यध्वनिः इति द्वौ प्रकार। प्रथमम् अर्थान्तरसंक्रमितवाच्यध्वनिं दर्शयति। अर्थात् वाच्यस्य अर्थस्य अर्थान्तरे संक्रमणं भवति, अर्थान्तररूपेण परिणामः भवति, अर्थान्तररूपेण किञ्चित् परिवर्तनं दृश्यते। कदली कदली, करवः करवः, करिराजकरः करिराजकरः, भुवनत्रितयेऽपि बिभर्ति तुलाम्, इदमूरु युगं न चमूरु दृशः। त्रिषु लोकेषु अपि अस्याः सुन्दर्याः ऊरुद्वयं सादृश्यं न बिभर्ति, सादृश्यं न धारयति। अर्थात् अस्य सादृश्यं नास्ति, निरुपमम् एतत्, असमानम्। कदली कदली एव, करवः करवः एव। करवः नाम हस्तस्य अयं भागः, करवः। करिराजकरः करिराजकरः, करिराजस्य शुण्डा, शुण्डादण्ड एव। अर्थात् एतत् सादृश्यं प्राप्तुं न अर्हति इत्यर्थः। तस्य अर्थं स एव विवृणोति। अत्र द्वितीयकदल्यादिशब्दाः पौनरुक्त्यभिया सामान्यकदल्यादिरूपे मुख्यार्थे बाधिता जाड्यादिगुणविशिष्ट कदल्यादिरूपम् अर्थं बोधयन्ति। जाड्यातिशयश्च व्यङ्ग्यः। सत्यं कदली कदली इत्यत्र द्वौ शब्दौ, समानौ द्वौ शब्दौ। करवः करवः, समानौ द्वौ शब्दौ दृश्यते। करिराजकरः करिराजकरः, समानौ द्वौ शब्दौ दृश्यते। करिराजकरः करिराजकरः। एवं शब्दद्वयस्य प्रयोगेण किं जातं? पुनरुक्तिदोषः एव दृश्यते। इदं किम्? इदं पुस्तकम् इति वक्तव्यम्। इदं पुस्तकम् इति उच्यते चेत् दार्ढ्येन कदाचित् ज्ञापनकाले द्विवारं त्रिवारं वक्तव्यं भवति, किन्तु अत्र तथा नास्ति। प्रसङ्गः भिन्नः। पाठनकाले द्विवारं त्रिवारं वक्तव्यं भवति, किन्तु एतत् किं जलम् इति वक्तव्ये। एतत् जलं जलं, पुस्तकं पुस्तकं, मम गृहं गृहम् इति द्विवारम् उच्यते चेत् दोषः, पुनरुक्तिः दोषः इति उच्यते। अतः लिखति एषः अत्र द्वितीयकदल्यादिशब्दाः, द्वितीयः कदली इति शब्दः, करवः इति शब्दः, कैराज इति शब्दः पौनरुक्त्यभिया पुनरुक्तिदोषभयात् सामान्यकदल्यादिरूपे मुख्यार्थे बाधिताः भवन्ति। सामान्यकदलीवृक्षः इति मुख्यार्थः यः अस्ति तत्र बाधिताः भवन्ति ते शब्दाः।
द्वितीयतः स्थिताः शब्दाः। तर्हि किमर्थं प्रकाशयन्ति? जाड्यादिगुणविशिष्ट कदल्यादिरूपमर्थं बोधयन्ति। जाड्यादिगुणविशिष्ट कदल्यादिरूपमर्थं लक्षयन्ति इत्यर्थः। कदली वा जाड्यगुणविशिष्टा अस्ति भो, साम्यं प्राप्तुं नार्हति। करभः वा जाड्यादिगुणविशिष्ट, तव आकृतिः एव सम्यक् नास्ति, सौन्दर्यं नास्ति आकृतौ इत्यादिगुणविशिष्ट करभः। करिराजकरः जाड्यादिगुणविशिष्टः, कृष्णवर्णादिगुणविशिष्टः, कुत्सितः। जाड्यादिगुणविशिष्ट कदल्यादिरूपमर्थं बोधयन्ति। तर्हि जाड्यादिगुणविशिष्ट जाड्यादिदोषविशिष्टाः कदली करभ करिराजकराः द्वितीयशब्देषु लक्षणा भवति। व्यङ्ग्यार्थः कः अस्ति अत्र? जाड्यातिशयश्च व्यङ्ग्यः। अत्यन्तं जराः एते, सादृश्यं प्राप्तुं नार्हन्ति इत्यादिः अर्थः व्यङ्ग्यः। वक्तव्यः अर्थः स एव खलु, सादृश्यं प्राप्तुं नार्हन्ति जडत्वादि दोषवत्वात् इति वक्तव्यः अर्थः। व्यङ्ग्यस्तरे स एव अर्थः प्रदर्शितः। लक्षणामूलध्वनिः, लक्षणकार्यानन्तरं व्यङ्ग्यार्थः अस्माभिः स्वीक्रियते। अत्र अर्थान्तरसङ्क्रमितवाच्यध्वनिः इति दर्शयति। कदली पुनः कदली इत्युक्तः। अत्र कदली सामान्यार्थे वृक्षः एव, सामान्यवृक्षः। कदली चेत् सामान्यवृक्षः जाड्यादिदोषविशिष्टकदली, सा विवक्षा अत्र अस्ति। अयं न मुख्यार्थः। मुख्यार्थः एव अस्तु इति स्वीक्रियते चेत् अत्र अस्ति खलु, पुनः प्रयोगः क्रियते चेत् दोषः। तस्मादत्र लक्ष्यार्थः अनिवार्यतया स्वीकार्यः भवति। लोके इत्थं प्रयोगः अस्ति, एवं प्रयोगः अस्ति लोके। कविना केवलम् उत्पादितः प्रयोगः न भवति। तर्हि अत्र जाड्यादिगुणवैशिष्ट्यम् अत्र अस्ति। अत्र जनर सामान्यमेव, एवं लक्ष्यार्थः। लक्षणा तत्र अस्ति। जाड्यातिशयः प्रयोजनं स च अर्थः व्यङ्ग्यस्तरे तिष्ठति। गङ्गायां घोषः, गङ्गातीरे घोषः इति लक्ष्यार्थे स्वीकृते सति शीतत्वपावनत्वादय अर्थाः व्यङ्ग्यरूपेण लभ्यन्ते। तस्मात् लक्षणामूलध्वनिः भवति। अर्थान्तरसङ्क्रमणम् इत्युक्ते किं स्वारस्यम्? वृक्षः इत्यर्थः विलक्षणवृक्षरूपेण परिणतः अस्ति। विलक्षणवृक्षरूपेण परिणतः। अर्थान्तरसङ्क्रमणम् बाधनं न जातं, वृक्षत्वस्य बाधनं न जातं। वृक्षत्वेन साकम् अन्यत् ऐड् जातं, मिश्रणं जातं। तस्मात् अर्थान्तरसङ्क्रमणरूप अत्र मुख्यार्थबाधः। तस्मात् लक्षणा अत्र उद्भवति। अर्थान्तरसङ्क्रमणरूप मुख्यार्थबाधः अस्ति,
तस्मात् लक्षणः प्रवर्तते। अर्थान्तरसङ्क्रमितवाच्यध्वनिः वाच्यार्थः अर्थान्तरं प्रति संक्रामितः अस्ति, अर्थान्तररूपेण परिणतः अस्ति। वृक्षत्वं तथैव स्थितं खलु। गङ्गायां घोषः इत्यत्र तथा न जातः। गङ्गाप्रवाहे घोषः, विशिष्टप्रवाहे घोषः इत्यस्ति वा? नास्ति। अत्र तथा नास्ति। कदली इति पूर्वं वृक्ष एव, अत्रापि वृक्ष एव, किञ्चित् विशिष्टः वृक्षः। वृक्षत्वं तथैव स्थितः। तस्मात् अर्थान्तरसङ्क्रमितवाच्यत्वम् इत्युच्यते। पार्थक्यमस्ति खलु। गङ्गायां घोषः इत्यत्र मुख्यार्थः गङ्गाशब्दस्य जलप्रवाहः इत्यर्थः, लक्ष्यार्थः तीरं, विशिष्टप्रवाहः इति लक्ष्यार्थः न स्वीकृतः। अत्र तथा न, विशिष्टवृक्षत्वेन द्वितीयकदलीशब्दार्थः स्वीकृतः। लक्ष्य अर्थान्तरसङ्क्रमितवाच्यत्वम्। कदली कदली। इदानीं कदली कदली इति श्लोकात् पूर्वं यद् विवरणमस्ति तत् पश्यामः। अविवक्षितवाच्यो नाम ध्वनिः अर्थान्तरसङ्क्रमितवाच्यः अत्यन्त तिरस्कृतवाच्यश्चेति द्विविधः। लक्षणामूलध्वनिः इति यः अस्ति सः अर्थान्तरसङ्क्रमितवाच्यः अत्यन्त तिरस्कृतवाच्यः इति द्विविधः। यत्र स्वयमनुपयुज्यमानः मुख्योऽर्थः स्वविशेषरूपे अर्थान्तरे परिणमति तत्र मुख्यार्थस्य स्वविशेषरूप अर्थान्तरसङ्क्रमितत्वात् अर्थान्तरसङ्क्रमितवाच्यत्वम्। यत्र स्वयमनुपयुज्यमानः मुख्यः अर्थः, अत्र मुख्यार्थः वृक्षसामान्यः अनुपयुज्यमानः। किमर्थम्? अत्र उक्त एव अस्ति। पुनः उच्यते चेत् पुनरुक्तिः स्वयं निरुपयुक्तः भूत्वा किं करोति? विशेषरूपे अर्थान्तरे परिणमति। स्वमूलस्य एव विशेषरूपे अर्थान्तरे परिणमति। तथैव जानतमत्र तत्र मुख्यार्थस्य स्वविशेषरूप अर्थान्तरसङ्क्रमितत्वात् मुख्यार्थः सामान्यवृक्षः विशिष्टवृक्षरूप अर्थान्तर परिणामं प्राप्तवान्। वृक्षत्वमेव त्यक्त्वा न गतवान्। अर्थान्तरसङ्क्रमितवाच्यत्वम् अत्र सिद्ध्यति। मुख्य अर्थः स्वयं अनुपयुज्यमानः अर्थात् बाध्यमानः इत्यर्थः। पौनरुक्त्यर्थ बाध्यमानः सन् लक्षणावृत्तिः अस्माभिः ज्ञायते चेत् तत्र विवरणीयं किमपि नास्ति। मुख्यार्थबाधः जायमानः पुनरुक्तिकारणः। मुख्यार्थस्य पूर्णतया त्यागः न सम्भवति। मुख्यार्थः एव विशिष्टरूपम् अर्थान्तरं प्राप्नोति। विशिष्टरूपम् अर्थान्तरं प्राप्नोति खलु। तस्मात् अर्थान्तरसङ्क्रमितः। कदली कदली करवः करवः इत्यादि उदाहरणं
स्पष्टम्। यत्र पुनः स्वार्थं सर्वथा परित्यजन् अर्थान्तरे परिणमति तत्र मुख्यार्थस्य अत्यन्ततिरस्कृतवाच्यत्वम्। यत्र पुनः स्व अर्थं सर्वथा त्यक्त्वा स्वकीयं मुख्यम् अर्थं सर्वथा सर्वदृष्ट्या त्यक्त्वा पूर्णतया त्यक्त्वा परित्यजन् अर्थान्तरे परिणमति। अर्थं त्यक्त्वा भिन्नमेव अर्थं स्वीकरोति शब्दः। तत्र मुख्यार्थस्य अत्यन्ततिरस्कृतवाच्यत्वम्। उदाहरणं पश्यामः चेत् स्पष्टं भवति। निश्वासान्ध इवादर्शश्चन्द्रमा न प्रकाशते। एतत् भवतां कदाचित् ग्रन्थे आसीत्। निश्वासान्ध इवादर्शः चन्द्रमा न प्रकाशते। रविसङ्क्रान्तसौभाग्यस्तुषारावृतमण्डलः निश्वासान्ध इवादर्शश्चन्द्रमा न प्रकाशते। तो वाल्मीकिरामायणस्य पद्यम्, अरण्यकाण्ड। पञ्चवट्यां हेमन्तऋतुवर्णनं भवति। हेमन्तकाले हिमपातः भवति, शैत्यं भवति। तत्र गोदावर्यां स्नानं कुर्वन्ति रामलक्ष्मण सीता। प्रातः प्रातः स्नानं करते ब्राह्मे मुहूर्ते चोत्थाय। प्रातः प्रातः नाम अस्माकं प्रातःकालः न, सार्धत्रिवादनकालेन प्रातःकालः। अस्माकं प्रातःकालः यदा कदापि भवति, तदा स्नानं कर्तव्यं नद्यां। तदा चन्द्रः दृष्टः। तदा लक्ष्मणः कथयति, रविसङ्क्रान्तसौभाग्यस्तुषारावृतमण्डलः निश्वासान्ध इवादर्शः चन्द्रमा न प्रकाशते। रविसङ्क्रान्तसौभाग्यः इत्यस्य ज्योतिषशास्त्रस्वारस्येन महान् अर्थः अस्ति। तस्य स्वरूपं वर्णनीयं चेत् एकः वर्गः आवश्यकः। तं रविसङ्क्रान्तसौभाग्यः चन्द्रमा। रविसङ्क्रान्तिः इति द्वादशसङ्क्रान्तयः सम्भवन्ति। अस्माभिः केवलम् एका सङ्क्रान्तिः सङ्क्रमणम् इति स्वीक्रियते, मकरसङ्क्रमणम्। द्वादशसङ्क्रान्तयः भवन्ति। महत् स्वारस्यमस्ति। सूर्येण सङ्क्रामितकान्तिमान्, सूर्यस्य कान्तिः खलु चन्द्रस्य कान्तिः। सूर्यात् सौभाग्यं तस्य प्रकाशः सङ्क्रामितः अस्ति। रविसङ्क्रान्तसौभाग्यः। तुषारावृतमण्डलः। तुषारः हिमः, तुहिनः, तुषारस्तुहिनं हिमम् इति। तुषार आवृतमण्डलः। तुषारेण आवृतं मण्डलं यस्य सः तुषारावृतमण्डलः, अर्थात् हिमावृतमण्डलः चन्द्रः। निश्वासान्धः आदर्शः इव न प्रकाशते। निश्वासेन अन्धः आदर्शः इव। आदर्शः दर्पणः। दर्पणस्य पुरस्तात् निश्वासः क्रियते चेत् किं भवति? तत्र प्रकाशमान्द्यम् उत्पद्यते, शैनिङ्ग् गच्छति। निश्वासेन अन्धः दर्पणः इव
चंद्रमा न प्रकाशते। चंद्रमसि हिमावरणमस्ति, एवं दर्पणोपरि अस्माकं निश्वासः भवति चेत् किं भवति? डिम् भवति, कलर् डिम् भवति दर्पणे, क्षणे तथा भवति। विश्वासेन अंधीभूतः दर्पणः इव चन्द्रमाः अपि न प्रकाशते। चन्द्रमाः न प्रकाशते। उत्तरार्धं प्रदत्तवान् अयं ग्रन्थकारः, तत्रैव अस्ति उदाहरणं। विश्वासान्धैव आदर्शः चन्द्रमा न प्रकाशते। अस्य विवरणं करोति। अत्र अन्धशब्दः मुख्यार्थे बाधिते प्रकाशरूपमर्थं बोधयति। अन्धशब्दः मुख्यार्थे बाधिते सति अन्धशब्दस्य मुख्यार्थबाधः सम्भवति। दर्पण अन्धः, विश्वासेन अन्धः दर्पणः इव चन्द्रमा न प्रकाशते। दर्पणः अन्धः न भवति लोके। चक्षुरिन्द्रियं यस्य भवति, तत् चक्षुरिन्द्रियं यदि स्वसामर्थ्यं नाशयति, सामर्थ्यात् हीनं भवति, तदा सः जनः अन्धः इति उच्यते। दर्पणस्य चक्षुरेव नास्ति, तस्य पुनः अन्धत्वं न सम्भवति। किन्तु कविः उक्तवान् दर्पणः अन्धः, अन्धः आदर्शः, अन्धः दर्पणः इव। अन्धशब्देन कविः विवक्षति यत् चक्षुः यस्य अन्धं जातमस्ति, चक्षुषः प्रकाशः गच्छति, रिफ्लेक्षन् पवर् यदस्ति तत् अपगच्छति, तस्मात् केवलं वैट् दृश्यते। महाभारतादिषु भवद्भिः धृतराष्ट्रस्य पात्रं दृष्टं स्यात्। महाभारतादिषु तथा प्रदर्श्यते नाटकादिषु। एवं वैट् करोति चक्षुः, केवलं वैटिश् भवति, तस्य प्रकाशनसामर्थ्यम् अपगच्छति चक्षुषः, तस्मात् अन्धः। तर्हि प्रकाशनसामर्थ्याभावः विवक्ष्यते। प्रकाशनसामर्थ्याभावः विवक्ष्यते। विश्वासेन दर्पणः अन्धः नाम मंदप्रकाशयुक्तः इत्यर्थः। प्रतिफलन सामर्थ्यरहितः दर्पणः इव। प्रतिफलन सामर्थ्यरहितः, प्रतिबिंबन सामर्थ्यरहितः दर्पणः इव। अंधशब्दस्य मुख्यार्थः बाध्यते। अंधः नाम चक्षुर्हीनः। चक्षुर्हीनरूपः मुख्यार्थः अत्र न युज्यते दर्पणे, किन्तु प्रतिबिंबन सामर्थ्यरहितः दर्पणः इति लक्ष्यार्थः स्वीक्रियते। प्रतिबिंबन सामर्थ्यरहितः दर्पणः इव चन्द्रमाः अपि न प्रकाशते। सम्यक् जातम्। तस्मात् अत्र अन्धशब्दः मुख्यार्थे बाधिते अप्रकाशरूपमर्थं बोधयति। अप्रकाशरूपम् अर्थं लक्षणया प्रतिपादयति। अप्रकाशातिशयश्च व्यङ्ग्यो। चन्द्रमा अत्यन्तं प्रकाशरहितः अस्त्यस्मिन् काले तुषारकारणात् इति व्यङ्ग्यार्थः भवति। अप्रकाश अतिशयः आधिक्यम्, अप्रकाशस्य आधिक्यमत्र व्यङ्ग्यम्। अंधत्व अप्रकाशत्वयोः सामान्य विशेषभावाभावात् अर्थांतर संक्रमितवाच्य न अर्थांतर संक्रमितवाच्यत्वं प्रत्यय।
अंधः प्रकाशरहितः अत्र सामान्यरूपार्थः अत्र विशेषरूपः अर्थात मुख्यस्य अर्थस्य पूर्णतया तिरस्कारः न जातः विशिष्टरूपः अर्थस्तु स्वीकृतः अत्र मुख्यस्य अर्थस्य तिरस्कारः एव जातः तो एतयोर्मध्ये सामान्य विशेषभावसम्बन्धः सम्भवति वा न सम्भवति मुख्यः अर्थः त्यक्तः त्यक्त एव तिष्ठति अत्र मुख्यः अर्थः प्रथमं त्यज्यते वृक्षरूपार्थः अत्र प्रतिपादितास्ति कारणात् अत्र उत्पन्नः समार्थस्वामी त्यज्यते अयमेव किञ्चित् परिष्कृत्य लक्ष्यरूपम् अयमेव अन्धः एव विशिष्टः अन्धः इति अत्र न स्वीकृतः मुख्यस्य अर्थस्य पूर्णतया तिरस्कारः एव जातः तस्मात् मुख्यार्थबाधे द्वैविध्यम् अर्थान्तरसंक्रमितत्वमेकम् अत्यन्त तिरस्कृतत्वमेकम् इति मुख्यार्थबाधस्य द्वैविध्यमस्ति वस्तुतः मुख्यार्थबाधस्य द्वैविध्यमाश्रित्य प्रकारद्वयं वर्णितः स्पष्टमस्ति खलु बाधितः अर्थः अत्र पुनः न स्वीक्रियते बाधितः अर्थः अत्र परिष्कृत्य स्वीकृतः अस्ति जाड्यमान्द्यादिगुणविशिष्टः कदलीवृक्षः इति लक्ष्यार्थः सामान्यः वृक्षः इत्यर्थः वाच्यार्थः गङ्गायां घोषः इत्यत्रापि एवमेव एवमस्ति गङ्गाप्रवाहे घोषः इति अर्थः सम्भवति वाच्यार्थः गङ्गातीरे घोषः इति लक्ष्यार्थः भवति लक्ष्यार्थे प्राप्ते सति पुनः वाच्यार्थग्रहणादिकं तत्र न दृश्यते वाच्यार्थस्य परिष्कारेण कोऽपि अर्थः स्वीकृतः इति नास्ति विशिष्टप्रवाहरूपार्थः लक्ष्यस्तरे न स्वीकृतः अस्माभिः तर्हि मुख्यः अर्थः अत्यन्तं तिरस्क्रियते अत्यन्ततिरस्कृतः वाच्यः वाच्यः अत्यन्तं तिरस्कृतः कदाचित् किं भवति अस्माभिः कुत्रचित् जाब् कृते अप्लै क्रियते वयं गच्छामः तदा अस्माभिः यत्र अप्लै कृतमस्ति तद्रूपेण जाब् न लभ्यते तदा सः कथयति भवान् अत्र कंप्यूटर वर्क कृते अप्लै कृतवान् भवान् एवं करोतु कंप्यूटर वर्किंग एंड कंप्यूटर रिपेयरिंग तादृशमेकं जाब् अस्ति अन्यत् नास्ति तर्हि सः जनः किञ्चित् परिष्कृत्य स्वीकृतः पूर्वं बाधितः किञ्चित् परिष्कृत्य स्वीकृतः कदाचित् किं भवति भवतः जाब् दातुं न शक्यं भवान् गच्छति अत्यन्ततिरस्कारः अत्र मुख्यस्य अर्थस्य अत्यन्ततिरस्कारः भवति गङ्गायां घोषः इत्यत्रापि तथैव कलिङ्गस्थासितः इत्यत्रापि तथैव अत्यन्ततिरस्कारः भवति मुख्यस्य अर्थस्य निश्वासान्वयवादर्शश्चन्द्रमा न प्रकाशते अत्र अन्धशब्दः मुख्यार्थे बाधिते सति अप्रकाशरूपमर्थं लक्षणया बोधयति अप्रकाशातिशयश्च व्यङ्ग्य अन्धत्वाप्रकाशत्वयोः अन्धत्व अप्रकाशत्वयोर्मध्ये सामान्य विशेष भाव अभावात् सामान्य विशेष भावः एतयोर्मध्ये नास्ति इति कारणात् न अर्थान्तरसंक्रमितत्वम् अत्र न भवति किन्तु अत्यन्त तिरस्कृतत्वमेव भवति सामान्य विशेषभावसम्बन्धः अत्र तदस्ति चेत् अर्थान्तरसंक्रमितवाच्यत्वं भवति
नास्ति चेत् न भवति। तदा कैश्चिदुक्तम् पूर्णः श्लोकः उच्यते चेदस्माकम् अवगमनं सम्यक् भवितुमर्हति। तदा दर्पणकारैतर्ये अस्ति। अन्यदुदाहरणम् गुरुभिः तथैव उक्तं निःश्वासान् दैवादर्शश्चन्द्रमा न प्रकाशते। श्लोकस्य अर्धभागः दीयते उदाहरणं तथा न देयते। पूर्णः श्लोकः देयः इति केचन उक्तवन्तः। तर्हि अस्तु भमदम्यवेसत्तो संस्कृतरूपम् अत्र न प्रदत्तं। भ्रमधार्मिकविस्रब्धः विश्वस्तः विस्रब्धः विश्वस्तः प्राकृते समानते सत्थ इत्येव भवति। विसत्थो विश्वस्तः स शुन ओ अद्य मारि ओ देन स शुनकः अद्य मारितः तेन गोलाणि कच्छ कुडंगवासिना दरि असीहेन। गोदा नदी कच्छ कुंजवासिना दृप्तसिंहेन दर्यसिंहेन इति प्राकृतपद्यं। तत् गाथासप्तशत्यामस्ति हालकवेः। इदानीम् एवं न उक्तवान्। एषः उक्तवान् ईदृशेषु स्थलेषु लक्षणा शङ्का न कार्या। लक्षणा नास्ति अत्र। तदर्थम् उदाहरणम्। लक्षणा अस्ति इति बुद्धिः भवति। लक्षणामूलध्वनिः अत्र स्यात् इति भ्रमः भवति। किन्तु लक्षणामूलध्वनेः एतत् स्थलं न भवति इत्यत्र एतदुदाहृतम्। पश्यामः अर्थः कीदृशः अस्ति अस्य। हे धार्मिक भ्रम अटतु, विश्वस्तः भूत्वा अट, विश्वासयुक्तः भूत्वा भ्रमतु अत्र। तो हि सः शुनकः तेन अद्य मारितः। सः शुनकः यः अस्ति, तव पीडकः, तव भयजनकः यः शुनकः अस्ति, सः तेन मारितः। तेन नाम केन? गोदावरी कच्छ प्रदेशे, गोदावर्याः तत्र तीरप्रदेशे निवसता दृप्तसिंहेन, गर्वितसिंहेन सः शुनकः मारितः, यः तव पीडकः आसीत्। तस्मादिदानीं यथेच्छं भ्रम। कोऽपि अर्थः न स्फुरति खलु। हे धार्मिक भ्रम, भमदम्यवेसत्थो। हे धार्मिक विश्रब्धः, विश्वासयुक्तः भूत्वा यथेच्छं सञ्चरतु। तो हि गोदावर्याः कच्छप्रदेशे तीर अन्तप्रदेशे निवसता वासिना निवसता दृप्तसिंहेन गर्वितसिंहेन मारितः सः शुनकः। शुनकः तव बाधकः आसीत्। किं जातमस्ति? गोदावर्याः तीरे
पुष्पं पत्रम् इत्यादिकं नेतुं कश्चित् धार्मिकः वृद्धः आगच्छति स्म। स एव प्रदेशः कस्याश्चित् वेश्यायाः संकेतप्रदेशः आसीत्। संकेतस्थानं तस्य अर्थात् परपुरुष संगमस्थानमासीत्। तत् ग्रामात् किञ्चित् बहिः टौन् एरिया। प्रतिदिनं वृद्धः आगच्छति। धार्मिकः सः पुष्पं स्वीकर्तुम् आगच्छति, पत्रं स्वीकर्तुम् आगच्छति। पुष्पाणि स्युः प्रायः तीरप्रदेशे पुष्पाणि स्वीकर्तुम् आगच्छति। अन्यथा बुद्ध्या नागच्छति अथवा परपीडा कर्तव्या इत्यपि बुद्धिः नास्ति तस्य। एकदिनमागतवान्, दिनद्वयमागतवान्, सप्ताहपर्यन्तं जातम्, अग्रे अग्रे इत्थमेव प्रवर्तते। पूर्वम् अयं नागच्छति स्म, इदानीम् एतत् स्थानं सम्यक् दृष्टवान्, पुष्पं पत्रं सम्यक् अस्ति अत्र इति आगमनं प्रारब्धवान् धार्मिकः। इदानीम् अस्याः क्लेशः उत्पन्नः। परपुरुषः कोऽपि समागच्छति, तेन साकं सङ्गमे शीर्षिते अयं वृद्धः आगच्छति। हरे राम राम पुष्पं स्वीकरोति। तदा एषा तत्र अस्ति चेत् ग्रामात् बहिः एकाकिनी त्वं किं करोषि अत्र इति पृच्छति वृद्धः। वृद्धानां जिज्ञासा नास्ति। महान् संशयः भवति। भवान् कस्य पुत्रः इति पृच्छति। भवन्तः कति भ्रातरः? सा लीस्ट् स्वीकृत्य किं करोति इत्यादि गच्छति। वृद्धाः एवं कुर्वन्ति, तमेव पृच्छति। अस्माकं काले तु वृद्धानां कृते गौरवं महत् आसीत्, इदानीं तथा न दृश्यते एवं वदति। एवं वृद्धब्राह्मणः अयं धार्मिकः प्रतिदिनम् आगच्छति। तस्याः सङ्केतस्थानं तत् इति सः न जानाति। यदि जानाति तर्हि कदाचित् नागच्छति। इदानीम् अस्याः क्लेशः उत्पद्यमानः अस्ति। कथञ्चित् सः ब्राह्मणः स्थगनीयः अस्ति। अरे ब्राह्मणोत्तम, अत्र मागच्छतु इति कथयति चेत् किमर्थम् इति सः पृच्छति। अरे ब्राह्मणा मागच्छतु प्लीस् इति वक्तव्यं। विवक्षितः अर्थः। मम क्लेशः अस्ति अत्र। मम जीवनम् अस्मात् स्थानादेव चलति। एतत् स्थानं नास्ति चेत् मम लैफ् नास्ति, धनार्जनं नास्ति मम। भवान् आगच्छति चेत् विग्रहः उत्पद्यते। प्लीस् मागच्छतु अत्र इति वक्तव्यम्। तदा सा महिला पुरुषापेक्षया द्विगुणिता बुद्धिः स्त्रीणां भवति इत्यस्ति। चातुर्यं बहु, ईदृशेषु अंशेषु चातुर्यं बहु अस्ति। तस्मात् सा उक्तवती, इदं वाक्यं ब्राह्मणं प्रति सा उक्तवती। कदाचित् तस्मिन् तीरे कश्चित् शुनकः आगच्छन्नासीत्। शुनकस्य स्पर्शः न कर्तव्यः इत्यस्ति। शुनकस्पर्शः क्रियते चेत् स्नानं कर्तव्यम्। तस्मात् ब्राह्मणः शुनकः आगच्छति, आगच्छतु इति कथयति। एतद् दृश्यं सा कदाचित् दृष्टवती। तस्मात् सा कथयति, रे धार्मिक, इदानीं विश्वासयुक्ततया भवान् अत्र यथेच्छं सञ्चरति। यतोहि तव पीडकः शुनकः नास्ति वा? किं जातम् इति सः पृष्टः। तदा सा उक्तवती, अत्रैव तीरे
निवसता वासं कुर्वता गर्वितेन सिंहेन मारिता. ओ मारितो वा? भवतु भवतु. इति किञ्चित् अग्रे गतः. कुत्रत्येन सिंहेन? तथा आरभ्य ब्राह्मणः न गतः. तदेव वासं करोति वा? न गच्छामि, अहं न गच्छामि. तस्याः कथमस्ति? गोदा नदी कच्छ कुञ्जवासिना. कच्छस्य कुञ्जं, कुञ्जं नाम बुशस्, बुश्. कुञ्जे निवसति. कच्छं नाम तीरप्रदेशः. तीरस्यापि अन्तभागः. तीरस्य अन्तभागः, ततः परं साक्षात् सरिदेव. तत्र कुञ्जेषु तिष्ठति सर्वत्र. सः पुनः अद्य सम्प्रति दृप्तः अस्ति. सः दृप्तः सिंहः शुनकं मारितः. ततः तत् श्रुत्वा ततः परं सः धार्मिकः नागतः. तो हि प्रतिदिनम् आगच्छति. लोचनकारः एतद् विस्तरेण विवृतः. सः पत्रादिकमपि स्वीकरोति स्म. कुञ्जं यद्भवति तस्य पत्रादिकमपि स्वीकरोति. पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति इत्यते. पत्रादिकं स्वीकृत्य तत्र विच्छायीकरणं जातं. पूर्वं सम्यक् आवृतमासीत्. पत्रं स्वीकृत्य सर्वं लूस् कृतं. सर्वत्र अन्तः दृश्यते. सङ्केतस्थानं नश्यतस्ति. तस्मादेषः एवं कृतं. सः शुनकः सिंहः नास्ति, वस्तुतः किमपि नास्ति. सा कल्पयित्वा उक्तवती. सिंहस्य सा तत्र न वर्तते. अत्र भ्रमधार्मिक इत्यतः भ्रमणस्य विधिः प्रकृते अनुपयुज्यमानतया भ्रमण निषेधे पर्यवस्यति इति विपरीतलक्षणाशङ्का न कार्या. लक्षणायां कश्चन प्रकारः अस्ति. वैपरीत्यसम्बन्धेनापि लक्षणा भवति. श्लोकः अस्ति खलु. शरदां शतम् उपकृतं बहु तत्र किमुच्यते. सुजनता प्रथिता भवता परं विदधतीदृशमेव सदा सखे सुखितमास्व ततः शरदां शतम्. वैपरीत्य संबंधेन लक्षण उल्टा अर्थ. उपकृतं नाम अपकृतम् इत्यर्थः. अत्रापि तथा एव भ्रमधार्मिक चेत् मा भ्रम अत्र मागच्छतु इति अर्थः वस्तुतः. अत्र मागच्छतु इति विवक्षया भ्रमधार्मिक विस्रब्धः शुनकः मारितः इत्यादि वाक्यप्रयोगः कृतः. मा भ्रमतु इति बुद्ध्या. मा भ्रम, अरे प्लीस् अत्र मागच्छतु. तर्हि भ्रम इत्यस्य वाक्यस्तरे भ्रमधार्मिक विस्रब्धः विश्वासयुक्तः सन् भ्रमतु सञ्चरतु अत्र. यतोहि गोदावरी तीरस्य कुञ्जवासिना कुञ्ज निवासिना दृप्तसिंहेन गर्वितेन कुपितेन सिंहेन सः शुनकः शब्देन तव पीडकः यः अस्ति मध्ये मध्ये त्वां मार्गे पीडयति सः मार्गे. त्वं भ्रमतु इदानीं पीडा नास्ति इति फलति. तर्हि भ्रम इति वाच्यस्तरे विधिः अस्ति.
मा भ्रम इति भ्रमणस्य निषेधः विवक्षितार्थः वस्तुतः वक्त्र्याः कृते। तस्मिन् अर्थे पर्यवस्य अन्तिमार्थः सः मा भ्रम। मा भ्रम इत्यर्थः विवक्षितः। भ्रम इति उक्तिः। एवमस्ति इति कारणात् विपरीतलक्षणाशङ्का अत्र न कार्या। वैपरीत्यसम्बन्धेन अत्र लक्षणा न वक्तव्या। लाक्षणिका अर्थः अत्र नास्ति। लक्षणोदाहरणम् एतत् पद्यं न भवति। तथा भ्रमस्तु उत्पद्यते। वैपरीत्यसम्बन्धेन लक्षणा भ्रम धार्मिकविश्रब्दः अन्तिमविवक्षासि मा भ्रम। उपकृतम् अपकृतम् तथा भवति खलु। सम्यक् प्रतिपादनं करोति। यत्र खलु विधि निषेधौ उत्पत्स्यमानौ एव निषेधविध्योः पर्यवसतः तत्रैव तदवसर यत्र पुनः प्रकरणादिपर्यालोचनेन निषेधयोः निषेधविधि अवगम्येते तत्र ध्वनित्वमेव। तदुक्तं क्वचित् बाध्यतया ख्यातिः क्वचित् ख्यातस्य बाधनं पूर्वत्र लक्षणैव स्यात् उत्तरत्राविधैवतु। एतत् सर्वदा परीक्षायां भवति। धर्मधार्मिकविश्रब्दः विपरीतलक्षणा शङ्का न कार्या अत्र।